दशकम् अन् भगवान् स्वरूपवो माहात्म्यवौ सान्द्रानन्दावबोधात्मकम् अनुपमिदं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशदसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुपुरुषार्थात्मकं ब्रह्मतत्त्वम् तत्तावद्धादिसाक्षात् गुरुभवनपुरे अन्दभाग्यं जनानाम् एवं दुर्लभ्यवस्तून्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाजाधिया वा भजति क्षुद्रतैव स्फुटेयम् एते तावत् वयं तु स्थिरतरमनसा विश्वपीडाभगत्यै निःशेषात्मानमेनम् गुरुपवनपुराधीश एवाश्रयामः सत्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूतेर्भूतेन्द्रियैस्ते वपुरुधि बहुशः श्रूयदे व्यासवाक्यम् तत्स्वच्छत्वाद्यदच्छादित परसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्यारमन्दे श्रुतिमदिमधुरे सुग्रहे विग्रहे ते निष्कम्बे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे േകമുക്തലി സുഭഗതമേ നിർമ്മലബ്രഹ്മസിന്ധൗ കല്യം വിമലതരം സഹുസദാത്മാ കന്നോ നിഷ്കളി വജ ത്കലാസ്വേവൂമൻ നിർവ്യപോ निष्कारणमजभजसे भजसे यत्क्रियामीक्षणाख्यां तेनैवो देदिलीना तस्यासं तस्यासं शुद्धमंशं कमपि सत्वरूपं। सत्त्वरूपं सत्त्वं धृत्वा दधासि त्वमखिमविभवाकुण्ठ वैकुण्ठरूपं तत्ते ൈകസാരം സുഹൃതി ജനദൃശ്യാം പൂർണ്ണ പുണ്യവതാരം ലക്ഷ്മി ലീലി ലയനം അമൃത സന്ദസന്ദോഹമന്ദസിഞ്ചിന്തകുരനുഗലയേ മാരുതഗാരനാഥ कष्टादे सृष्टिजेष्टा बहुदर भवखे दावहा जीवभाजा इत्येवम पूर्वमालोजिद मजिदमया नैव मध्यभिजाने नोजे जीवा कथमवा मधुरतरमिदं त्वत्वपुश्चिद्रसारद्रं नेत्रे श्रोत्रे च पीत्वा परमरसुधाबोधिपूरेरमेरन् नम्राणां सन्निधत्ते सततमभि पुरस्तैरनभ्यर्थितानपि अर्थान् कामानजस्रं विदरसि परमानन्द सान्द्राम् गतिं च इत्थं निशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वम् क्षुद्रं तं शक्रवाढी त्रुममभिलष देव्यर्थमर्थिप्रजोयम् कारुण्यात् काममन्यं ददधि खलु वरे स्वात्मदस्त्वं विशेषात् ऐश्वर्यादीशदेने जगदि परजने स्वात्मनोऽपीश्वरस्त्वम् त्वय्युच्चैरारमन्दि प्रतिपदमधुरे चेतनास्फीदभाग्याः त्वं चात्मा रामये वेदि अतुलगुणगणाधारशौरे नमस्ते ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणां तेजस्संहारि वीर्यम् വിമലമപിയശോ നിസ്പൃഹൈോഭഗീതം അംഗാസ്സാസ് സാ ശ്രീരവിദസി നേ സർ തദ്ദഗാരവാസിര ഭഗവ് ശബ്ദമുഖ്യാശ്രയോ സി ശ്രീഗുരുവാ ശരണം